श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनां मुभमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतान शृण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामभित्रयवतो गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ सहस्रशीरुषा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्येनातिरोहति एतावानस्य महिमा अथोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्त्व उदयीत् पुरुषः पादोऽस्येहाद्भवात् पुनः तथो विश्वं व्यक्रामद् शासनानजने अभि तस्मात् विराडजायत विराजो अधिपूरुषः सजातो अत्यरिश्चत पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वदः वसन्तो अस्यासीदाज्यम् ग्रीष्मयुग्मः शरद्रविः सप्तास्यासन् परितयः त्रिसप्तः समितकृताः देवायत्यघ्नन्तन्वानाः अभद्नन् पुरुषं वशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्याऋषयश्च ये तस्मादज्ञात् सर्वौदः सम्प्रतं प्रषदाध्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादज्ञात् सर्वौदः रुचः सामानि जग्जुरे छन्दागुंसि जग्जुरे तस्माद् यदुस्तस्मानजायत तस्मादस्माजायन्त एकेशो भयादतः गावोह जग्जुरे तस्माज्जाता अजावयः यत्पुरुषं व्यततो कथिताभ्यकल्पयन् मुखं किमस्य गौ बाहु का ऊरुबाधा उच्चयते ब्राह्मणोः मुखमासीत् बाहुराजन्यकृतः ऊरुतस्य त्वैश्च पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्याम् आसीदन्तरिक्षं शीष्णौद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते दादापुरस्थाद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्चतस्रजः त्वमेवं विद्वान्नमृत ह्य भवति अन्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानि सृजन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो नारायणाय ॐ नभ्यः सम्भूत पृथिव्ये रसा आच्छ विश्वकर्मणः समवर्ततादि तस्य त्वष्टा वितद्रूपमेदे तत्पुरुषस्य विश्वमाचारमग्रे वेदाहमेतं पुरुषं हान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान्नमृत एव भवते नान्यः पन्था विद्यते ह्यनाय प्रजापतिश्शर्तिगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् परेर्जेनां पदमिच्छन्ति वेदसः यो देवेभ्यः दपति यो देवानां पुरोहितः
पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये वृषं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणां तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगाधुभेषजं षण्णो अस्तुधिपते तं चतुष्पते ॐ शान्तिः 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 ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च गूल्याय च नमः पार्श्याय च भार्श्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्भ्याय च फैन्याय च नमः शिखत्याय च प्रवाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् तञ्च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे त्रयमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे श्रेयं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुधिनं च मे ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ॐ यदक्षरपदभ्रष्टं मात्राहीनं त्वयद्भवेत् तत्सर्वं संविधां देवनारायणि नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समस्वसाईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा समस्वसाईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वरः हरिः ॐ दत्तश्री साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ॐ
గజానన ఆది పూజ్య దేవ గజానన జయ జయ హే గజానన Govinda, Sita Guru Govinda.
पार्वतीपते हरे पशुपते गंगाधरा शिव गौरीपते हर गंगाधरा शिव गौरीपते
శ్రీనివాస వెంకటేశ శ్రీనివాస వెంకటేశ జన పరిపాల తిరుపతి గిరివాస గోవింద గరుడ వాహన గోవింద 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 శ్రీనివాస గోవింద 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 శ్రీనివాస గోవింద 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 భక్తినివాస గోవింద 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 భక్తినివాస గోవింద శ్రీనివాస వెంకటేశ జగన పరిపాల తిరుపతి గిరివాస గోవింద గరుడ వాహన గోవింద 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 శ్రీనివాస గోవింద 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 శ్రీనివాస గోవింద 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 శ్రీనివాస గోవింద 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 శ్రీనివాస గోవింద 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 భక్తినివాస గోవింద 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 భక్తినివాస గోవింద శ్రీనివాస వెంకటేశ
कीर्तनं गोविन्द हरि गोविन्द शान्ति शान्ति समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की।